श्रीगुरुभ्यो नमः। हरि ओम्। चतुर्थः पाठः समाप्तः आसीत्। चतुर्थपाठे अस्माभिः एते अंशाः पठिताः। कारणस्य लक्षणं किमिति दृष्टं। किमासीत्? यस्य कार्यात् पूर्वभावो नियतः अनन्यता सिद्धश्च तत् कारणम् इति। अनन्तरं कार्यस्यापि लक्षणं दृष्टं। यस्य कार्य नाम अनन्यता सिद्धश्च नाम पश्चाद्भावित्वं, नाम यस्य कार्यात् पूर्वभावः नियतः इत्यासीत्, पश्चाद्भावः नियतः, अनन्तरम् अनन्यता सिद्धश्च यद्भवति तत् कार्यं भवति इति कार्यस्यापि लक्षणं दृष्टम्। अनन्तरं कारणलक्षणे लक्षणविषये मतान्तरं नाम यत्तु मतम् इति दृष्टं। नाम कार्यानुकृत अन्वयव्यतिरेकी कारणम् इति दृष्ट्वा तत्र खण्डनमपि कृतम्। अव्याप्तिदोषः अस्ति तत्र, यतः आकाशसत्त्वे घटसत्त्वम् इति वक्तुं शक्यते, परन्तु आकाशाभावे घटाभावः इति वक्तुं न शक्यते, व्यतिरेकः न सम्भवति इत्यतः तदपि दृष्टं। कारणस्य भेदाः तद् न दृष्टम्, अधुना द्रष्टव्यम्। सम्बन्धभेदोऽपि न दृष्टः। समवायसंयोगयोः स्वरूपमिति नाम यथा पाठक्रमः तत्र लिखितः अस्ति पुस्तके, स्वाध्यायपुस्तके, तद्वत् तत्र सर्वमपि नास्ति, परन्तु विषयाः तु सन्ति। अतः अग्रे गच्छामः। अत्र अस्मिन् पाठे सर्वमपि कवर् भवति, नाम पूरितं भवति। इदानीं पञ्चमः पाठः अस्ति, कारणस्य भेदाः प्रमाणस्य करणत्वञ्च इति। कारणस्य भेदाः उच्यन्ते अधुना। तर्हि अग्रे आदितः किञ्चित् पश्यामः। किमासीत्? प्रमाकरणं प्रमाणमिति दृष्टं। तत्र करणं नाम किम् इत्युक्ते साधकतमं करणम् इत्युक्तं। साधकतमम् इत्यस्य अतिशयितं साधकं साधकतमम् इत्युक्तं, नाम प्रकृष्टकारणमित्यपि उक्तं। नाम करणं नाम प्रकृष्टकारणमिति प्राप्तं। तर्हि कारणस्य लक्षणं किम् इत्युक्ते अस्माभिः दृष्टमासीत्, यस्य कार्यात् पूर्वभावः नियतः अनन्यता सिद्धश्च तत् कारणं भवति इत्यपि दृष्टमासीत्। अनन्तरं तदेव कारणं दृष्टम्। अधुना तदेव पुनः एकवारं वदामि। प्रमाणं नाम प्रमायाः करणं प्रमाणं, करणशब्दस्य साधकतमं करणं नाम प्रकृष्टकारणम् इत्यर्थः लभ्यते। कारणमित्यस्य यस्य कार्यात् पूर्वभावः नियतः अनन्यता सिद्धश्च तत् कारणं भवति इत्यपि ज्ञातं। तत्र अनन्यतासिद्धिः इत्यागतम्। अनन्यतासिद्धिः नाम अन्यतासिद्धिः शून्यः इत्यर्थः। अन्यतासिद्धिः नाम किं? क्लुप्तनियतपूर्ववर्तिना एव कार्यसम्भवे तत्सहभूतम् अन्यतासिद्धम् इत्यपि दृष्टमासीत्। अधुना कारणस्य भेदः उच्यते। कारणं कतिविधम् इति आदौ ज्ञातव्यं। कारणं त्रिविधं भवति। कथं? समवायिकारणम्, असमवायिकारणं, निमित्तकारणम् इति कारणं त्रिविधमस्ति। तत्र प्रथमं पश्यामः। प्रथममस्ति समवायिकारणं। प्रथमं किं? समवायिकारणं। तर्हि समवायिकारणं नाम किम् इति आदौ ज्ञातव्यं। यत् समवेतं कार्यमुत्पद्यते तत् समवायिकारणम् इत्युक्तं। किं? यत् समवेतं कार्यमुत्पद्यते तत् समवायिकारणम्। अत्र पश्यन्तु, यत् समवेतम् इत्यस्ति। यत् समवेतम् इत्यस्य अर्थः आदौ ज्ञातव्यः। यत् समवेतम् इत्युक्ते यदनुयोगिक समवाय प्रतियोगी इत्यर्थः। लिखन्तु यदि अपेक्षते चेत्, अत्र न लिखितमस्ति। यत् समवेतम् इत्यस्य यदनुयोगिक समवाय प्रतियोगी इत्यर्थः। यदनुयोगिक समवाय प्रतियोगी नाम सामान्यतया समवेतम् इत्यस्य समवाय प्रतियोगी इत्यर्थः। तर्हि यत् समवेतम् इत्युक्ते यदनुयोगिक समवाय प्रतियोगी इत्यर्थः। तर्हि अत्र अनुयोगी नाम किं, प्रतियोगी नाम किम् इत्यादिकं ज्ञातव्यं। तदपि न ज्ञायते। अतः किञ्चित् अग्रिमचित्रं प्रति गच्छामः। तत्र निरूपितमस्ति मया अग्रे कुत्रचित्, तदादौ पश्यामः। अत्र आदौ पश्यामः, अनन्तरं पुनः पृष्ठे गच्छामः। आदौ अनुयोगी प्रतियोगी सम्बन्धः सर्वं ज्ञातव्यम्।
पश्यामः। सम्बन्धस्य कश्चन अनुयोगी भवति, प्रतियोगी अपि भवति। उदाहरणार्थम् इदानीं भूतले घटः वर्तते, भूतले घटः वर्तते। घटः केन सम्बन्धेन भूतले अस्ति इत्युक्ते संयोगसम्बन्धेन वर्तते। केन सम्बन्धेन? संयोगसम्बन्धेन घटः भूतले वर्तते। संयोगसम्बन्धो नाम अनित्यसम्बन्धः सः। इदानीं घटम् इतः निष्कासयामः चेत् संयोगः नश्यति। अतः घटः भूतले अस्ति अनित्यसम्बन्धेन। कीदृश अनित्यसम्बन्धः इत्युक्ते संयोगसम्बन्धेन वर्तते। तर्हि सम्बन्धस्य अनुयोगी भवति, प्रतियोगी अपि भवति। तर्हि अनुयोगी नाम किम्? आधारस्तु अनुयोगिनः, आधेयस्तु प्रतियोगिनः इति नियमः अत्र अस्ति। आधारः अनुयोगी भवति, आधेयः सर्वदा प्रतियोगी भवति। आधारः अनुयोगी भवति, आधेयः प्रतियोगी भवति। इदानीं पश्यामः आधारः कः, आधेयः कः इति। घटः कुत्र अस्ति? भूतले अस्ति। केन सम्बन्धेन अस्ति? संयोगसम्बन्धेन अस्ति। तर्हि अधुना पश्यतु, सम्बन्धः कः तर्हि? संयोगः। अत्र आधारः, इदानीं घटस्य आधारः कः? भूतलम्। अतः भूतलं भवति संयोगसम्बन्धस्य अनुयोगी। सम्बन्धस्य अनुयोगी भवति, किञ्चित् प्रतियोगी भवति। तर्हि सम्बन्धः कः अत्र? संयोगः। यतः घटः अस्ति भूतले संयोगसम्बन्धेन, अतः सम्बन्धस्य, संयोगसम्बन्धस्य अनुयोगी भवति भूतलम्। कुतः? आधारः सर्वदा किं भवति इत्युक्तम्? अनुयोगी भवति इत्युक्तम्। अनन्तरं सम्बन्धस्य प्रतियोगी किं भवति इत्युक्ते आधेयः भवति। इदानीं भूतले किम् अस्ति? घटः अस्ति। तर्हि भूतलं भवति आधारः, तत्र यद् भवति तद् भवति आधेयः। भूतले यद् भवति, भूतले यः भवति नाम अत्र घटः भवति, अतः घटः किं भवति? आधेयः भवति। तर्हि आधेयः किं भवति? प्रतियोगी भवति। तर्हि आधारः अनुयोगी नाम भूतलम् अनुयोगी भवति, आधेयः घटः भवति प्रतियोगी। तद्वदेव अत्र पश्यामः। इदानीं कुत्र उत्पलमस्ति, रक्तोत्पलम् अथवा कमलमस्ति। कमले किमस्ति? रक्तरूपमस्ति, रक्तिमा अस्ति, रक्तरूपमस्ति। केन सम्बन्धेन अस्ति इत्युक्ते समवायसम्बन्धेन अस्ति। समवायसम्बन्धः नाम नित्यः सम्बन्धः सः। समवायसम्बन्धः नित्यसम्बन्धः। नित्यत्वे सति अनेकसमवेतत्वं, नित्यत्वे सति सम्बन्धत्वम् इत्युच्यते। नित्योऽपि सम्बन्धोऽपि। नित्यः सम्बन्धः किमुच्यते? समवायसम्बन्धः। नाम रक्तरूपम् इतः निष्कासयितुं न शक्नुमः। यथा अत्र घटं निष्कासयितुं शक्नुमः भूतलात्, अपसरणं कर्तुं शक्नुमः, तद्वत् तत्र रूपस्य अपसरणं न शक्यते। नाम समवायः नित्यः, सर्वदा तिष्ठति। अतः समवायः अनयोः सम्बन्धः। कयोः? उत्पलरक्तरूपयोः। नाम उत्पले रक्तरूपमस्ति, केन सम्बन्धेन? समवायसम्बन्धेन। तर्हि सम्बन्धस्य अनुयोगी भवति, प्रतियोगी भवति इत्युक्तम्। तर्हि कस्य आधारः कः अत्र? नाम अत्र रक्तरूपम् अस्ति। रक्तरूपस्य आधारः कः? पुष्पं खलु, नाम कमलपुष्पम् अथवा उत्पलपुष्पं भवति रक्तरूपस्य आधारः। रक्तरूपं कुत्र अस्ति? कमले अस्ति खलु, पुष्पे अस्ति। अतः पुष्पं भवति आधारः, अतः पुष्पं भवति अनुयोगी। अनन्तरं पुष्पे किमस्ति? रक्तरूपम् अस्ति, अतः रक्तरूपं भवति प्रतियोगी। रक्तरूपं भवति प्रतियोगी। तर्हि आधारः भवति अनुयोगी, आधेयः भवति प्रतियोगी। कस्य? सम्बन्धस्य। इदानीं समवायसम्बन्धस्य अनुयोगी भवति उत्पलं नाम आधारः। समवायसम्बन्धस्य प्रतियोगी भवति रक्तरूपं नाम प्रतियोगी भवति। आधेयः खलु रक्तरूपम्, अतः प्रतियोगी भवति इत्येतावत् ज्ञातव्यम्।
अत्र उदाहरणे भवानेव वदतु। उदाहरणार्थं किमस्ति? घटः अस्ति, घटे रूपमस्ति, घटे रूपमस्ति, केन सम्बन्धेन अस्ति? समवायसम्बन्धेन अस्ति। घटे रूपमस्ति समवायसम्बन्धेन। तर्हि इदानीं समवायसम्बन्धस्य अनियोगी किं भवति? वदतु। अनियोगी घटः भवति, अनियोगी घटः भवति। नाम घटः कीदृशः? आधारः खलु। घटः आधारः इत्यतः घटः भवति अनियोगी। घटे किमस्ति? रूपमस्ति। रूपं किम् अत्र? आधेयः, अतः आधेयः भवति प्रतियोगी। तद्वदेव इदानीं पक्षी अस्ति, तत्र किमस्ति? उड्डयनक्रिया वर्तते, पक्षिणी उड्डयनक्रिया वर्तते। केन सम्बन्धेन अस्ति क्रिया? समवायसम्बन्धेन अस्ति। क्रिया समवायसम्बन्धेन अस्ति। इदानीं समवायसम्बन्धस्य अनुयोगी किं भवति? पक्षी भवति। अनुयोगी भवति पक्षी। प्रतियोगी किं भवति? उड्डयनक्रिया क्रिया भवति। यतः आधारः कः? पक्षी। उड्डयनक्रियायाः आधारः भवति पक्षी, आधेयः भवति उड्डयनक्रिया, अतः उड्डयनक्रिया भवति प्रतियोगी, पक्षी भवति अनियोगी। तद्वदेव आकाशे आकाशत्वम् इति अस्ति विशेषः। आकाशे किं कः विशेषः अस्ति? आकाशत्वम् इति विशेषः अस्ति। अथवा एतद् मास्तु, एतत् मया तर्कप्रवेशानुगुणं निर्मितमासीत्, तदेव चित्रम् अत्र योजितम्, अतः तद् मास्तु। विशेषशब्दस्य अत्र किञ्चित् विपरीत अन्यः अर्थः अस्ति। तर्हि एतावता आधेय अनियोगी प्रतियोगी किं भवति इति ज्ञातं खलु। तर्हि पूर्वं मया अग्रे गतमिति भासते। पृष्ठे गच्छामः पुनः। आरम्भात् पश्यामः पुनः। समवायिकारणे आस्म खलु। तर्हि समवायिकारणं नाम किम्? अधुना यत् समवेतं कार्यम् उत्पद्यते तत् समवायिकारणम् इत्युक्तम्। इदानीं यत् समवेतम् इत्यस्य कः अर्थः वर्णितः? यदनुयोगिक समवाय प्रतियोगी इत्यस्य कः अर्थः? अत्र समवायसम्बन्धः कश्चन भवति, तस्य अनुयोगी प्रतियोगी उभयमपि ज्ञातव्यम्। अवगतं? तर्हि यत् समवेतं नाम यदनुयोगिक समवाय प्रतियोगी कार्यमुत्पद्यते तत् समवायिकारणं भवति। उदाहरणार्थं पश्यामः। पटात्मककार्यं तन्तौ समवायसम्बन्धेन उत्पद्यते, अतः पटं प्रति तन्तुः समवायिकारणं भवति। पश्यतु, यत् समवेतं नाम सामान्यतया अर्थमादौ वर्णयामि। यत्र समवायसम्बन्धेन कार्यमुत्पद्यते तत् समवायिकारणं भवति। यत्र कुत्र? तन्तौ। तन्तौ किं भवति? समवायसम्बन्धेन पटरूपकार्यम् उत्पद्यते। तन्तौ समवायसम्बन्धेन नाम नित्यसम्बन्धेन पटरूपकार्यम् उत्पद्यते, अतः तन्तुः पटं प्रति समवायिकारणं भवति। अवगतं वा? यत् समवेतं नाम यत्र समवायसम्बन्धेन सम्बद्धं सत् इत्यर्थः। यत्र समवायसम्बन्धेन सम्बद्धं सत् कार्यमुत्पद्यते तत् समवायिकारणम्। अथवा यदनुयोगिकसमवायप्रतियोगी। अधुना पश्यामः। तन्तौ पटः अस्ति। तन्तौ पटः अस्ति। केन सम्बन्धेन? समवायसम्बन्धेन। अत्र वदतु, अनुयोगी कः प्रतियोगी कः? यतः तन्तौ पटः उत्पद्यते, तर्हि तन्तुः भवति आधारः, अतः तन्तुः भवति अनियोगी। तत्र किम् उत्पद्यते? पटः उत्पद्यते, अतः पटः भवति प्रतियोगी। अवगतं? तर्हि तन्तुः अनियोगी, पटः प्रतियोगी। अधुना अत्र आगच्छतु। यत् समवेतम् इत्युक्तं खलु, तर्हि तस्य अर्थः कः वर्णितः? यदनुयोगिक समवाय प्रतियोगी। यदनुयोगिक, अनुयोगी किमत्र? तन्तुः। तर्हि यदनुयोगिक, तन्तु अनुयोगिक नाम अनुयोगी अत्र अस्ति इत्यर्थः। तन्तु अनुयोगिक समवाय प्रतियोगी कः? पटः। तदेव समवाय प्रतियोगी रूपकार्यम् उत्पद्यते, अतः तत्
तत् यत्पदेन यद् गृहीतं तदेव तत्पदेन ग्राह्यं यत्पदेन किं गृहीतं यदनुयोगिक इत्यनेन किं गृहीतमासीत् तन्तु अनुयोगिक इति गृहीतमासीत् अतः तत्पदेनापि तन्तुः एव गृह्यते तर्हि तत् नाम तन्तुः समवायिकारणं भवति किं प्रति पटं प्रति प्रतियोगी एषः पटः अनुयोगी भवति तन्तुः तर्हि यत् समवेतं नाम यदनुयोगिकसमवायप्रतियोगी कार्यम् उत्पद्यते तत् समवायिकारणं भवति इत्यपि अर्थः भवति अथवा यत् समवेतम् इत्यस्य यत्र समवायसम्बन्धेन सम्बद्धं सत् कार्यम् उत्पद्यते यत्र कुत्र तन्तौ समवायसम्बन्धेन सम्बद्धं सत् कार्यं पटरूपकार्यम् उत्पद्यते अतः तन्तुः पटं प्रति समवायिकारणं भवति इति एकरीत्या अपररीत्या यदनुयोगिकसमवायप्रतियोगी कार्यम् उत्पद्यते तत् समवायिकारणं यदनुयोगिक नाम तन्तु अनुयोगिक समवायसम्बन्धस्य प्रतियोगी भवति पटः तादृशपटरूपकार्यम् उत्पद्यते कुत्र यत्र नाम तन्तौ अतः तत् तन्तुः पटस्य समवायिकारणं भवति इत्यर्थः भवति तर्हि यत्र समवायसम्बन्धेन कार्यं भवति तदेव किं भवति समवायिकारणं भवति अतः पटं प्रति तन्तुः समवायिकारणम् इति ज्ञातम् इति समवायिकारणस्य लक्षणं स्वरूपम् उक्तम् अग्रे पृष्ठे इतोपि एकमस्ति एवमेव पटरूपं प्रति पटः समवायिकारणं भवति पटरूपं प्रति पटः पूर्वं किम् उक्तं पटं प्रति तन्तुः समवायिकारणं भवति इत्युक्तम् इदानीं पटे रूपमस्ति खलु पटे रूपमस्ति तादृशरूपं प्रति पटः भवति समवायिकारणं पटं प्रति तन्तुः समवायिकारणं पटे विद्यमानरूपं प्रति पटः समवायिकारणं कथमिति पश्यामः इदानीम् अत्र लक्षणसमन्वयः कर्तव्यः यत् समवेतं कार्यमुत्पद्यते तत् समवायिकारणम् आदौ एतद् वदतु पटरूपं कुत्र अस्ति पटे अस्ति पटरूपमस्ति पटे केन सम्बन्धेन अस्ति समवायसम्बन्धेन अस्ति तर्हि समवायसम्बन्धेन पटरूपमस्ति कुत्र पठे तर्हि अनुयोगी किं भवति पटः अनुयोगी भवति प्रतियोगी पटरूपं प्रतियोगी भवति तर्हि यदनुयोगिक इत्युक्ते पट अनुयोगिक समवायप्रतियोगी कः पटरूपं यदनुयोगिक पट अनुयोगिक समवायप्रतियोगी भवति पटरूपं किमर्थं पटः आधारः पटरूपस्य पटरूपं पटं विना तिष्ठति वा न तिष्ठति अतः पटरूपस्य आधारः भवति पटः नाम वस्त्रम् अतः पटः भवति आधारः नाम अनुयोगी पटे किमस्ति पटरूपं भवति आधेयः नाम आधारे यद् भवति तदाधेयः भवति पटरूपम् आधेयः अतः पटरूपं भवति प्रतियोगी तर्हि लक्षणसमन्वयं कुर्मः पूर्वोक्तरीत्या यत् समवेतं नाम यत् इत्यनेन इदानीं किं ग्राह्यं यत् इत्यनेन पटः यदनुयोगिक पट अनुयोगिक समवायप्रतियोगी पटरूपम् अतः पटरूपकार्यम् उत्पद्यते अतः तत् यत्पदेन यद् गृहीतं तदेव यत्पदेन किं गृहीतं पटः पटरूपं प्रति समवायिकारणं भवति अथवा एवमपि स्वीकर्तुं शक्यते यत्र समवायसम्बन्धेन सम्बद्धं सत् यत्र कुत्र पठे पटरूपं समवायसम्बन्धेन उत्पद्यते समवायसम्बन्धेन सम्बद्धं सत् उत्पद्यते अतः यत्र पठे पटरूपं समवायसम्बन्धेन सम्बद्धं सत् उत्पद्यते अवगतं पटरूपकार्यं पूर्वलक्षणेव गच्छामः यत्समवेतं पटसमवेतं नाम पटे समवायसम्बन्धेन सम्बद्धं सत् कार्यं किं कार्यं पटरूपकार्यम् उत्पद्यते अतः तत् नाम पटः
समवायिकारणं भवति किं प्रति पटरूपं प्रति इति स्पष्टं वा तर्हि यत् समवेतं कार्यम् उत्पद्यते तत् समवायिकारणं भवति इति सिद्धं तस्य उदाहरणं किम् इत्युक्ते पटं प्रति तन्तुः समवायिकारणं पटरूपं प्रति पटः समवायिकारणं भवति इति ज्ञातं भवति इदानीं पङ्क्तिं किञ्चित् पश्यामः पङ्क्तिं समाप्य अग्रिमपाठं श्वः पाठः इदानीं पश्यतु तच्च कारणं त्रिविधं तच्च कारणं कारणस्य निरूपणं कृतं यस्य कार्यभावात् पूर्वभावो यस्य कार्यात् पूर्वभावो नियतः अनन्यता सिद्धश्च तत् कारणं भवति इति सिद्धान्ते उक्तम् अनन्तरं तच्च कारणमिति आरब्धं तच्च कारणं नाम तादृशकारणं त्रिविधं भवति कथं समवायि असमवायि निमित्तभेदात् तर्हि समवायिकारणम् असमवायिकारणं निमित्तकारणमिति कारणं त्रिविधं भवति प्रथमं किं समवायिकारणम् अतः तस्य निरूपणं क्रियते तत्र नाम कारणेषु त्रिषु कारणेषु मध्ये यत् समवेतं कार्यम् उत्पद्यते यत् समवेतम् इत्यस्य द्विधा अर्थः यत्र समवायसम्बन्धेन सम्बद्धं सत् इत्यपि स्वीकर्तुं शक्यते अथवा यदनुयोगिक समवायप्रतियोगी इत्यर्थः तर्हि यत् समवेतम् उदाहरणार्थं तन्तु समवेतं तन्तौ समवायसम्बन्धेन सम्बद्धं सत् कार्यं पटरूपकार्यम् उत्पद्यते जन्यते अतः तत् नाम तन्तुः पटं प्रति समवायिकारणं भवति इति ज्ञायते तदेव दत्तं यथा तन्तवः पटस्य समवायिकारणं तन्तवः किं भवति पटस्य समवायिकारणं भवति यतः तन्तुष्वेव पटः समवेतो जायते न तुर्यादिषु तदादौ पश्यामः किमस्ति तन्तुषु एव पटः केन सम्बन्धेन भवति समवायसम्बन्धेन भवति न तु तुर्यादिषु तुरि नाम यन्त्रविशेषः खलु तुरि इत्यादिषु तन्तुः अस्ति पश्यन्तु तुरि इत्यादिषु तुरियन्त्रेपि अथवा वेम इत्यादिषु अपि तन्तुः अस्ति परन्तु केन सम्बन्धेन अस्ति संयोगेन अस्ति न तु समवायेन अतः तदेव पङ्क्तिः कथमस्ति यथा तन्तवः पटस्य समवायिकारणं यतः कारणं कथयति तन्तुषु एव पटः समवेतो जायते तन्तुषु एव पटः समवायसम्बन्धेन उत्पद्यते न तु तुर्यादिषु आदिपदेन वेमादिकं ग्रहीतुं शक्यते तर्हि तुरि यन्त्रविशेषे तन्तुः अस्ति परन्तु केन सम्बन्धेन संयोगेन न तु समवायेन अतः संयोगेन तन्तुः अस्ति चेत् नाम संयोगेन पटः अथवा पटः समवायेन अस्ति कुत्र तन्तौ पटः संयोगेन अस्ति कुत्र तुरीवेमादिषु यदा तन्तुना योजनं कृत्वा पटः निर्मितं भवति पटः इतः निष्कासयितुं शक्यते खलु कुतः तुरीवेमादितः निष्कासयितुं शक्यते परन्तु तन्तुतः पटस्य निष्कासनं न सम्भवति अतः पटः तन्तुषु एव समवेतो भवति समवायसम्बन्धेन युक्तो भवति सहितः भवति तुरीवेमादिषु पटः संयोगेन भवति न तु समवायेन अतः तुरीवेमादिकं पटस्य समवायिकारणं भवितुं नार्हति अपि तु किं भवति समवायिकारणं पटं प्रति तन्तुः एव समवायिकारणं भवति इति ज्ञातव्यम् इति समवायिकारणस्य लक्षणम् उक्तम् तदेव पटरूपकार्यं तन्तौ एव उत्पद्यते समवायसम्बन्धेन न तु तुरीवेमादिषु अतः अग्रे किञ्चित् कथयामि सम्बन्धः द्विविधः इदानीं सम्बन्धः आगतः खलु पूर्वं किम् उक्तं पश्यतु पटरूपकार्यं तन्तौ अस्ति केन सम्बन्धेन समवायसम्बन्धेन नित्यसम्बन्धेन इत्युक्तं तुरीवेमादिषु पटः अस्ति परन्तु केन सम्बन्धेन संयोगसम्बन्धेन इत्युक्तं तर्हि अत्र समवायः इत्युक्तम् अत्र संयोगः इत्युक्तं तर्हि संयोगः नाम कः समवायो नाम कः इति ज्ञातव्यम् अतः प्रसङ्गवशात् कथयति किं सम्बन्धः द्विविधः भवति एकः कः संयोगसम्बन्धः द्वितीयः किं समवायसम्बन्धः तर्हि संयोगसम्बन्धः कयोः भवति इत्युक्ते द्रव्ययोः सम्बन्धः संयोगः भवति द्रव्यं नाम द्रव्यमपि अग्रे उच्यते कति द्रव्याणि सन्ति इत्यादिकं
सामान्यतया इदानीं ज्ञातव्यं द्रव्यं पृथिवी अप तेज वायु आकाश काल दिक् आत्म मनांसि इति नवद्रव्याणि सन्ति। पृथिव्यप् तेजो वायु आकाश काल दिगात्म मनांसि नवैव इति तर्कसङ्ग्रहपङ्क्तिः। तर्हि नवद्रव्याणि सन्ति। कति द्रव्याणि सन्ति? नवद्रव्याणि सन्ति। तादृशद्रव्ययोः सम्बन्धः एव किम् उच्यते? संयोगः इत्युच्यते। अधुना पश्यतु, अत्र द्रव्यं हस्तः अपि द्रव्यमेव, नाम पृथिवीपदार्थः, अत्रापि अपरहस्तोऽपि द्रव्यमेव। तर्हि द्रव्ययोः एव संयोगः इति कश्चन सम्बन्धः सम्भवति। संयोगसम्बन्धः अनित्यः। एषः हस्तं निष्कासयति चेत् नश्यति। अतः संयोगसम्बन्धः द्रव्ययोः एव सम्भवति, अनित्यश्च। इदानीं पश्यतु, समवायसम्बन्धः नाम किम्? अयुतसिद्धयोः सम्बन्धः समवायः इत्युच्यते। अयुतसिद्धिः नाम किम् इति अग्रे श्वः पश्यामः। सामान्यतः इदानीम् अवगच्छन्तु, किं समवायसम्बन्धः नाम नित्यसम्बन्धः। सः कयोः भवति? अयुतसिद्धयोः भवति, न तु द्रव्ययोः। नाम द्रव्यमपि तत्र अन्तर्भवति कदाचित्, परन्तु अयुतसिद्धत्वमिति नाम अस्ति तस्य। अयुतसिद्धयोः सम्बन्धः एव समवायः भवति, द्रव्ययोः सम्बन्धः भवति संयोगः। पङ्क्तिं किञ्चित् पश्यामः, किमस्ति पङ्क्तौ? अधुना पश्यतु, ननु तन्तुसम्बन्धः एव तुर्यादिसम्बन्धोऽपि पटस्य विद्यते। यथा तन्तुसम्बन्धः इव, तन्तुसम्बन्धः यथा इव तुर्यादिसम्बन्धोऽपि पटस्य विद्यते। तदेव पूर्वमुक्तं खलु। अत्र पङ्क्तिं पश्यतु, तन्तुसम्बन्धः यथा पटेन साकमस्ति तद्वत् तुर्यादिसम्बन्धोऽपि पटेन साकमस्ति। अस्ति वा न वा? यथा तन्तुसम्बन्धः पटे अस्ति, तद्वत् तुरीसम्बन्धोऽपि पटेन साकमस्ति। पटस्य विद्यते। पङ्क्तिं पश्यतु, ननु तन्तुसम्बन्धः इव, यथा तन्तुसम्बन्धः पटस्य विद्यते, अन्वयः एवं पश्यतु, ननु तन्तुसम्बन्धः इव पटस्य विद्यते, तुर्यादिसम्बन्धोऽपि पटस्य विद्यते इति अन्वयः। यथा तन्तुसम्बन्धः पटस्य विद्यते तथा तुर्यादिसम्बन्धोऽपि पटस्य विद्यते, वर्तते। तर्हि तत् कथं तन्तुषु एव पटः समवेतो जायते न तुर्यादिषु इति प्रश्नः। तर्हि सम्बन्धस्तु उभयोर्मध्ये अस्ति। तन्तुसम्बन्धोऽपि पटे अस्ति, तुरीसम्बन्धोऽपि पटे अस्ति। तर्हि तन्तुषु एव समवेतं भवति, नाम तन्तुः एव समवायिकारणं, तुरीवेमादिकं समवायिकारणं न भवति इति भवान् कथं कथयति इति प्रश्नः। अवगतं खलु? ननु तन्तुसम्बन्धः इव तुर्यादिसम्बन्धोऽपि अस्ति, केन साकं? पटस्य विद्यते। तत् कथं तन्तुषु एव पटः समवेतो जायते? नाम पटेव समवायसम्बन्धेन, नाम समवायसम्बन्धः पटस्य समवायिकारणं भवति तन्तुः एव इति कथम् उच्यते? न तुर्यादिषु। तुर्यादिषु समवायसम्बन्धः नास्ति इति कथम् उच्यते भवता इति प्रश्नः। तत्र कथयति, सत्यं द्विविधः सम्बन्धः द्विविधः अस्ति। अग्रे उक्तं खलु मया, सम्बन्धः द्विविधः। किं? संयोगः समवायश्चेति। तत्र संयोगः कयोः? द्रव्ययोः। समवायस्य विशिष्य उच्यते तत्र अयुतसिद्धयोः सम्बन्धः समवायः। अयुतसिद्धयोः सम्बन्धः किं भवति? समवायः भवति। अन्ययोस्तु संयोग एव। अन्ययोः इति उक्तमत्र, परन्तु विशिष्य द्रव्ययोः सम्बन्धः संयोगः इत्युच्यते। तर्हि अयुतसिद्धिः नाम किमिति ज्ञातव्यं, तदग्रे वक्ष्यते। कौ पुनः अयुतसिद्धौ, तर्हि अयुतसिद्धयोः सम्बन्धः समवायः इत्युक्तं। तर्हि अयुतसिद्धौ कौ इति प्रश्नः। तत्र उच्यते, ययोर्मध्ये एकमविनश्यत् अपराश्रितमेवावतिष्ठते तौ अयुतसिद्धौ इति। तर्हि अयुतसिद्धस्य लक्षणं श्वः पश्यामः। एतावता अस्माभिः अद्य किं किं पठितं? नाम कारणस्य लक्षणं चलति। कारणम् आदौ प्रमाकरणं प्रमाणं। करणं नाम किं? साधकतमं करणं। साधकतमम् इत्यस्य अतिशयितं साधकं साधकतमम्। अतिशयितम् इत्यस्य प्रकृष्टकारणम् इत्यर्थः इति प्राप्तं। कारणं नाम किं? तत्र
यस्य कार्यात् पूर्वभावो नियतः अनन्यता सिद्धश्च तत्कारणं भवति इत्यपि दृष्टम्। अनन्तरं कारणं त्रिविधं। किं किं? समवायिकारणं, असमवायिकारणं, निमित्तकारणमिति। तत्र समवायिकारणं नाम किमुक्तं? यत् समवेतं कार्यम् उत्पद्यते तत् समवायिकारणम् इत्युक्तम्। उदाहरणं न तन्तुरूपं न, पटं प्रति तन्तुः, तन्तुः समवायिकारणं, पटरूपं प्रति पटः समवायिकारणं भवति इत्युक्तम्। सम्बन्धः कतिविधः? सम्बन्धसन्दर्भः कथमागतः? यथा पटसम्बन्धः तन्तुषु अस्ति तद्वत् तुर्यादिषु अपि अस्ति खलु। अतः तुरीवेमादिकमेव समवायिकारणं भवतु इति आशङ्का। तत्र उच्यते सम्बन्धः द्विविधः अस्ति। किं किं? संयोगसम्बन्धः, समवायसम्बन्धः। संयोगसम्बन्धः कुत्र सम्भवति? द्रव्ययोः। समवायसम्बन्धस्तु अयुतसिद्धयोः। समवायसम्बन्धः नित्यः, संयोगसम्बन्धः अनित्यः इत्येतावत् अद्य अस्माभिः दृष्टमस्ति। अग्रे अयुतसिद्धयोः सम्बन्धः समवायः इत्युक्तं। तर्हि कौ अयुतसिद्धौ इति श्वः पश्यामः। अस्तु।